केरळानन्दसन्धान भारताम्बा प्रियात्मजा उत्तिष्ठ अद्वैतबोद्धात्वम् कर्तव्यम् धर्मरक्षणम् कर्तव्यम् धर्मरक्षणम् <्कालडी> ग्राम नवादित्य ग्रामपूर्वाद्रिनवादित्यशुभोदय आर्याम्बा सुप्रजाचार्य ज्ञानकान्तिम् प्रसारय ज्ञानकान्तिम् प्रसारय <mingling> सेतुशीतलनगम् जनता प्रबुद्धा उज्जीविता च तव सूक्ति सुधारसेना भक्तिप्रसन्न हृदया कृति धर्मनिष्ठा आचार्य शङ्कर गुरो कुरु सुप्रभातम् आचार्य शङ्कर गुरो गुरुसुप्रभातम् गीतार्थसार मकरम् श्रीव्यास श्रीव्याससूत्र रचितामरवाच भाष्यः ृत्यम् प्रभाष्य कमनीयवचो निधित्वम् आचार्य शङ्कर गुरो कुरु सुप्रभातम् आचार्य शङ्कर गुरु कुरु सुप्रभातम् साक्षात् शिवः तव मनोहररूपमेत्य आविर्बभूव हि सनातन एवम् जनः सतत मामनुते समन्तात् आचार्य शङ्कर गुरु कुरु सुप्रभातम् कुरु सुप्रभातम् आचार्यपादकमलाञ्चितचित्तभृङ्गः श्रीपद्मपाद इति सार्थकर्नामधेयः शिष्याग्रणीस्तव चिकीर्षति वन्दनानि आचार्य शङ्कर गुरो कुरु सुप्रभातम् आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् कुरु सुप्रभातम् ूत्रभाष्य रचना रचितार्यभाष्यः श्रीद्वारकामठमलङ्कृतवान् स शिष्यः तत् सम्प्रदाय मधुनापि समाद्रियन्ते आचार्यशङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् विस्फार भोगिवर भोगतलस्य चाधः भेकी गता प्रसवमेव सुखम् कृता हि तत्रैव शृङ्गगिरिपीठमठ प्रतिष्ठा आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्र प्रभातम् पित्रर्चनातिथिविधौ खलु मण्डनस्य श्रीव्यास जैमिनि मुनी विधिनार्चितौ स्तः आकाशमार्ग समागतोऽसि समागतोऽसि समागतो आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् पार्श्वतलयो विवदन्ति कीराः वेदः स्वतः परत एव किमु स्वयं सोऽयम् स्वयम् भजति मण्डनपण्डितश्च आचार्यशङ्करगुरो कुरु सुप्रभातम् कुरु सुप्रभातम् कुरु सुप्रभातम् वादोपवादजितमण्डनमिश्रयेश त्वाम् स्तौति शृङ्गगिरिपीठ सुरेश्वराक्षः आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् ब्रह्मोपदेशमहिते తవ పంచమాగ సకల శాస్త్రకళా విద్యా సంపేది రే స్వయమహో పరతత్వేది ఆచార్య శంకర గురో గురు సుప్రభాత ఆచార్య శంకర గురో గురు సుప్రభాతం पूर्वजलधे तटभासितायायणस्य चरणे बदरी प्रदेशे संस्थापितम् विजयते ननुपीठयुग्मम् आचार्य शङ्कर गुरो गुरु सुप्रभातम् गुरु सुप्रभातम् धर्म प्रचार विषये खलु दीक्षितस्त्वम् सौरम् च शाक्तं अथ त्वया गणपतेर्मतमादृतम् हि आचार्य शंकर गुरु कुरु सुप्रभातम् कुरु सुप्रभातम् स्थापितानि त्वयाचार्य महालिङ्गानि पञ्च हि शृङ्गेर्याम् भोगलिङ्गं च नेपाले नीलकान्तकम् केदार भक्तिलिङ्गम् च मोक्षलिङ्गं चिदम्बरे काञ्चीमठे योगलिङ्गं सिद्धिस्थाने जगद्धिते सिद्धिस्थाने जगद्धिते सिद्धिस्थाने जगद्धिते दारिद्र्य दुःख परिपीडितया गृहिण्या भक्त्यर्पितामलकभैक्ष्यम् अहो गृहीत्वा अष्टापद आमलकवृष्टिवराम् अकार्षी आचार्य शङ्कर गुरु कुरु सुप्रभातम् कुरु सुप्रभातम् वार्धक्यरोगपरिबाधितमातृदेव्या वाञ्छाम् तु पूरयितुम् अद्भुतदिव्यशक्त्या पूर्णानदीम् स्वगृहमेव समानयस्त्वम् स्वगृहमेव समानयस्त्वम् आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् गुरुसुप्रभातम् श्रीनर्मदा जलमहाप्रलये च जाते सर्वम् जलम् निजकमण्डलुना प्रगृह्य भीति व्यपोह्य ननु रक्षितवान् प्रजास्त्वम् आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् कुरु सुप्रभातम् शास्त्रविषयान् हि समाचिनोषि संस्थापय सततमाचरणे स्वयम् तान् सत्ते जगद्गुरु विशेषयोगः आचार्य शङ्कर गुरो कुरु प्रभातम् भातम् गुरु सुख्यभातम् सु आदित्य विष्णु आदित्यविष्णुगणनाथ महेश्वराम्बा सम्पूजिता समतया मत दैवत समायतनम् प्रसिद्धम् आचार्य शङ्करा गुरु कुरु सुप्रभातम् कुरु सुप्रभातम् माणमुपपाद्य विजित्य सर्वान् शास्त्रीय वादनमितान् विमतान् सभासु अद्वैत मार्गमलम् समदर्शयस्तु आचार्य शङ्कर गुरो कुरु सुप्रभातम्